अथ श्रीकात्यायनी स्तोत्रम्। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु। मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै नमस्तस्यै। नमस्तस्यै नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं। पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां काम्रहषिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां काम्रहषिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां काम्रहषिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां कीं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां कीं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहशिणी कां धनदा धनमासना काम्बीज जपकारिणी काम्बीज तपमानसा कारिणी कां मन्त्रपूजिता काम्बीज जपधारिणी कां कीं कों कैकहठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा। परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ति विश्वभर्ति विश्वहर्ति विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीज जपतोषिते कां काम्बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कैकः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ति विश्वभर्ति विश्वहर्ति विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कैकः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ति विश्वभर्ति विश्वहर्ति विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीज जपतोषिते कां कां बीज जपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीज जपकारिणी कां बीज तपमानसा कारिणी कां मन्त्रपूजिता कां बीज जपधारिणी कां कीं कों कैकः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ति विश्वभर्ति विश्वहरति विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां कीं कों कैकहठः छः स्वाहारूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां कीं कों कैकहठः छः स्वाहारूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कां जपानन्दा काम्बीजजपतोषिते कां काम्बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी कां मन्त्रपूजिता काम्बीजजपधारिणी कां कीं कों कैकहठः छः स्वाहारूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता। कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिते काम काम्बीजजपदा सक्ता काम कामसन्तुता काम कामरहसिणी काम धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी काम मन्त्रपूजिता काम्बीजजपधारिणी काम किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिते काम काम्बीजजपदा सक्ता काम कामसन्तुता काम कामरहसिणी काम धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी काम मन्त्रपूजिता काम्बीजजपधारिणी काम किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिते काम काम्बीजजपदा सक्ता काम कामसन्तुता काम कामरहसिणी काम धनदा धनमासना काम्बीजजपकारिणी काम्बीजतपमानसा कारिणी काम मन्त्रपूजिता काम्बीजजपधारिणी काम किं कों कैकहठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिते। कां कां बीजजपदा सक्ता कां कामसन्तुता। कां कां रहशिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा। कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी। कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते। कां कां बीजजपदा सक्ता कां कामसन्तुता। कां कां रहशिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा। कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी। कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते। कां कां बीजजपदा सक्ता कां कामसन्तुता। कां कां रहशिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा। कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी। कां कीं कों कै कः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते। कां कां बीजजपदा सक्ता कां कामसन्तुता। कां कां रहसिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी कां कीं कों कैकः ठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते कां कां बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी कां कीं कों कैकः ठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते कां कां बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी कां कीं कों कैकः ठः छः स्वाहारूपणी या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते कां कां बीजजपदा सक्ता कां कामसन्तुता कां कां रहसिणी कां धनदा धनमासना कां बीजजपकारिणी कां बीजतपमानसा। कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी। कां कीं कों कैकः ठः छः स्वाहा रूपणी। या देवी सर्वभूतेषु मा कात्यायनी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। कञ्चनाभां कराभयं पद्मधरा मुकुटोज्ज्वलां स्मेरमुखी शिवपत्नी कात्यायनसुते नमोऽस्तु ते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परं दन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्ते विश्वभर्ते विश्वहर्ते विश्वप्रीता विश्वाचितां विश्वातीता कात्यायनसुते नमोऽस्तु ते। कां बीजा कां जपानन्दा कां बीजजपतोषिते। कां कां बीजजपदा सक्ता कां कामसन्तुता। कां कां रहसिणी कां धनदा धनमासना। कां बीजजपकारिणी कां बीजतपमानसा। कारिणी कां मन्त्रपूजिता कां बीजजपधारिणी। कां कीं कों कैकः ठः छः स्वाहा रूपणी। श्रीकात्यायनी स्तोत्रं श्रीकात्यायनी देव्यार्पणमस्तु। ॐ श्रीदेवी कात्यायन्यै नमः।